अथ द्वितीयोऽध्यायः। सूत उवाच धन्यो अहम् अधिभाग्यो अहं पावितो अहं महात्मभिः यत्पृष्टं सुमहत्पुण्यं पुराणं वेदविश्रुतं तद् अहं प्रवक्ष्यामि सर्वश्रुति अर्थसम्मतं रहस्यं सर्वशास्त्राणाम् आगमानाम् अनुत्तमं नत्वा तत्पदपङ्कजं सुललितं मुक्तिप्रदं योगिनां ब्रह्माद्यैः अपि सेवितं स्तुतिपरैः ध्येयं मुनीन्द्रैः सदा वक्ष्यामि अद्य सविस्तरं बहुरसं श्रीमत्पुराण उत्तमं भक्त्या सर्वरस आलयं भगवती नाम्ना प्रसिद्धं द्विजाः। या विद्या इति अभिधीयते श्रुतिपतेः शक्तिः सदा आद्यापरा सर्वज्ञा चित्ती निपुणा सर्व आशये संस्थिता दुर्ज्ञेया सुदुरात्मभिः च मुनिभिः ध्यान आस्पदं प्रापिता प्रत्यक्षा भवति इह सा भगवती सिद्धिप्रदा स्यात् सदा सृष्ट्वा अखिलं जगदिदं सदसत्स्वरूपं शक्त्या स्वया त्रिगुणया परिपाति विश्वं संहृत्य कल्पसमये रमते तथा एका तां सर्वविश्वजननीं मनसा स्मरामि। ब्रह्मा सृजति अखिलमेतत् इति प्रसिद्धं पौराणिकैः च कथितं खलु वेदविद्भिः विष्णोस्तु नाभिकमले किल तस्य जन्म तैः उक्तमेव सृजते न हि स स्वतन्त्रः विष्णुस्तु शेषशयने स्वपिति इति काले तन्नाभिपद्ममुकुले खलु तस्य जन्म आधारतां किल गतो अत्र सहस्रमौलिः सम्बोध्यतां स भगवान् हि कथं मुरारिः एकार्णवस्य सलिलं रसरूपमेव पात्रं विना न हि रसस्थितिः अस्ति कच्चित् या सर्वभूतविषये किल शक्तिरूपा तां सर्वभूतजननीं शरणं गतोऽस्मि योगनिद्रा मीलित अक्षं विष्णुं दृष्ट्वा अम्बुजे स्थितः अजः तुष्टावयां देवीं तामहं शरणं गतः तां ध्यात्वा सगुणं मायां मुक्तिदां निर्गुणां तथा वक्ष्ये पुराणमखिलं शृण्वन्तु मुनयः तु इह। पुराणम् उत्तमं पुण्यं श्रीमद्भागवत अभिधम् 18 श्लोकाः तत्र तु संस्कृताः स्कन्धाः 12 चैव अत्र कृष्णेन विहिताः शुभाः 300 पूर्णम् अध्यायाः 18 युताः स्मृताः 20 प्रथमे तत्र द्वितीये 12 तु 30 चैव तृतीये तु चतुर्थे 25 35 तथा अध्यायाः पञ्चमे परिकीर्तिताः 31 तथा षष्ठे 40 च सप्तमे अष्टमे तत्त्वसङ्ख्याश्च 50 नवमे तथा 13 तु सम्प्रोक्ताः दशमे मुनिना किल तथा च 11 स्कन्धे 24 ईरिताः 14 एव च अध्यायाः 12 मुनिसत्तमाः एवं संख्या समाख्याताः पुराणे अस्मिन् महात्मना 18 सहस्रीया संख्या च परिकीर्तिता सर्गश्च प्रतिसर्गश्च वंशः मन्वन्तराणि च वंश अनुचरितं चैव पुराणं पञ्चलक्षणं निर्गुणा या सदा नित्या व्यापिका विकृता शिवा योगगम्या अखिल आधारा तुर्या या च संस्थिता तस्याः तु सात्विकी शक्ति राजसी तामसी तथा महालक्ष्मीः सरस्वती महाकालीतिताः स्त्रियः तासां तिस्रूणां शक्तीनां देह अङ्गीकारलक्षणः सृष्ट्यर्थं च समाख्यातः सर्गः शास्त्रविशारदैः हरिद्रुहिण रुद्राणां समुत्पत्तिः ततः स्मृता पालन उत्पत्तिनाशार्थं प्रतिसर्गः स्मृतो हि सः सोम सूर्य उद्भवानां च राज्ञां वंशप्रकीर्तनं हिरण्यकशिपुः आदीनां वंशाः ते परिकीर्तिताः स्वायम्भुव मुखानां च मनूनां परिवर्णनं कालसंख्या तथा तेषां तत् मन्वन्तराणि च तेषां वंशानुकथनं वंशानुचरितं स्मृतं पञ्चलक्षणयुक्तानि भवन्ति मुनिसत्तमाः सपादलक्षं च तथा भारतं मुनिना कृतम् इतिहास इति प्रोक्तं पंचमं वेदसम्मतं शौनक उवाच कानि तानि पुराणानि ब्रूहि
सूत सविस्तरं कतिसङ्ख्यानि सर्वज्ञ श्रोतुकामाः वयं तु इह कलिकालविभीताः स्मः नैमिषारण्यवासिनः ब्रह्मणा अत्र समादिष्टाः चक्रं दत्त्वा मनोमयं कथितं तेन नः सर्वान् गच्छन्तु एतस्य पृष्ठतः नेमिः संशीर्यते यत्र स देशः पावनः स्मृतः कलेः तत्र प्रवेशः न कदाचित् सम्भविष्यति तावत् तिष्ठन्तु तत्रैव यावत् सत्ययुगं पुनः तच्छ्रुत्वा वचनं तस्य गृहीत्वा तत्कथानकं चालयन् निर्गतः तूर्णं सर्वदेशदिदृक्षया प्रेत्य अत्र चालयन् चक्रन् नेमिः शीर्णः अत्र पश्यतः तेन इदं नैमिषं प्रोक्तं क्षेत्रं परमपावनं कलिप्रवेशो नैव अत्र तस्मात् स्थानं कृतं मया मुनिभिः सिद्धसङ्गैश्च कलिभीतैः महात्मभिः पशुहीनाः कृतयज्ञाः पुरोडाशादिभिः किल काल अतिवाहनं कार्यं यावत् सत्ययुग आगमः भाग्ययोगेन सम्प्राप्तः सूत त्वं च अत्र सर्वथा कथय अद्य पुराणं हि पावनं ब्रह्मसम्मतं सूत शुश्रूषवः सर्वे भक्ता त्वं मतिमान् अथ निर्व्यापारा वयं नूनम् एकचित्ताः तथैव च त्वं सूत भव दीर्घायुः तापत्रय विवर्जितः कथय अद्य पुराणं हि पुण्यं भागवतं शिवं यत्र धर्मार्थकामानां वर्णनं विधिपूर्वकं विद्यां प्राप्य तया मोक्षः कथितः मुनिना किल द्वैपायनेन मुनिना कथितं यच्च पावनं न तृप्यामः वयं सूत कथां श्रुत्वा मनोरमां सकलगुणगणनाम एकपात्रं पवित्रम् अखिलभुवनमातुः नाट्यवत् यद्विचित्रं निखिलमलगणानां नाशकृत् कामकन्दं प्रकटय भगवत्या नामयुक्तं पुराणं श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां प्रथमस्कन्धे ग्रन्थसंख्या विषयवर्णनं नाम द्वितीयोऽध्यायः। श्रीजगदम्बार्पणमस्तु। अथ तृतीयोऽध्यायः। सूत उवाच शृण्वन्तु सम्प्रवक्ष्यामि पुराणानि मुनीश्वराः यथा श्रुतानि तत्त्वेन व्यासात् सत्यवती सुतात् म द्वयं भ द्वयं चैव भात्रयं वा चतुष्टयं अनपलिङ्गकु स्कानि पुराणानि पृथक् पृथक् 14,000 च मत्स्यम् आद्यं प्रकीर्तितं तथा ग्रहसहस्रं तु मार्कण्डेयं महाद्भुतं 14,000 तथा 500 च भविष्यं परिसङ्ख्यातं मुनिभिः तत्त्वदर्शिभिः 18,000 वै पुण्यं भागवतं किल तथा च अयुतसङ्ख्याकं पुराणं ब्रह्मसङ्ख्यकं 12 एव सहस्राणि ब्रह्माण्डं च शताधिकं तथा 18,000 ब्रह्मवैवर्तमेव च अयुतं वामन आख्यं च वायव्यं 600 च 24 संख्यातः सहस्राणि तु शौनक 23,000 वैष्णवं परम अद्भुतं 24,000 वाराहं परम अद्भुतं 16 एव सहस्राणि पुराणं च अग्निसंहितं 25,000 नारदं परमं मतं 55,000 पद्माख्यं विपुलं मतं 11,000 लिङ्गाख्यं च अतिविस्मृतं 19,000 गारुडं हरिभाषितं 17,000 च पुराणं कूर्मभाषितं 81,000 स्कन्दाख्यं परमाद्भुतं पुराणाख्या च संख्या च विस्तरेण मया अनगः तथैव उपपुराणानि शृण्वन्तु ऋषिसत्तमाः सनत्कुमारं प्रथमं नारसिंहं ततः परं नारदीयं शिवं चैव दौर्वाससम् अनुत्तमं कापिलं मानवं चैव तथा च उशनसं स्मृतं वारुणं कालिकाख्यं च साम्बं नन्दिकृतं शुभं सौरं पराशरप्रोक्तं आदित्यं च अतिविस्तरं माघेश्वरं भागवतं
वासिष्ठं च सविस्तरम् एतानि उपपुराणानि कथितानि महात्मभिः। 18 पुराणानि कृत्वा सत्यवतीसुतः भारत आख्यानमतुलं चक्रे तद् उपबृंहितं मन्वन्तरेषु सर्वेषु द्वापरे युगे प्रादुःकरोति धर्मार्थी पुराणानि यथाविधि। द्वापरे विष्णुः व्यासरूपेण सर्वदा वेदम् एकं स बहुधा कुरुते हितकाम्यया। अल्पायुषः अल्पबुद्धिंश्च विप्रान् ज्ञात्वा कलवत पुराणसंहितां पुण्यां कुरुते असौ युगे युगे स्त्रीशूद्रद्विजबन्धूनां न वेदश्रवणं मतं तेषामेव हितार्थाय पुराणानि कृतानि च। मन्वन्तरे सप्तमे अत्र शुभे वैवस्वत अभिधे अष्टाविंशतिमे प्राप्ते द्वापरे मुनिसत्तमाः व्यासः सत्यवती सूनुः गुरुः मे धर्मवित्तमः। 39 सम्प्राप्ते द्रौणिः व्यासः भविष्यति। अतीताः तु तथा व्यासाः 27 च पुराणसंहिताः तैस्तु कथितास्तु युगे युगे ऋषय ऊचुः ब्रूहि सूत महाभाग व्यासाः पूर्वयुग उद्भवाः वक्तारः तु पुराणानां द्वापरे युगे। सूत उवाच द्वापरे प्रथमे व्यस्ताः स्वयं वेदाः स्वयंभुवा प्रजापतिः द्वितीये तु द्वापरे व्यासकार्यकृत तृतीये च उशना व्यासः चतुर्थे तु बृहस्पतिः पंचमे सविता व्यासः षष्ठे मृत्युः तथा अपरे मघवा सप्तमे प्राप्ते वसिष्ठः तु अष्टमे स्मृतः सारस्वतः तु नवमे त्रिधामा दशमे तथा एकादशे अथ त्रिवर्षः भरद्वाजः ततः परं त्रयोदशे च अन्तरिक्षः धर्मश्चापि चतुर्दशे त्रय्यारुणिः पंचदशे षोडशे तु धनञ्जयः मेधातिथिः सप्तदशे व्रती हि अष्टादशे तथा अत्रिः 19 अथ गौतमस्तु ततः परम् उत्तमश्च एकविंशे अथ हर्यात्मा परिकीर्तितः वनो वा वाजश्रवाः चैव वेनः वाजश्रवाश्चैव सोमः अमुष्यायणः तथा वेनः वाजश्रवाश्चैव सोमः आमुष्यायणः तथा तृणबिन्दुः तथा व्यासः भार्गवः तु ततः परं ततः शक्तिः जातुकर्ण्यः कृष्णद्वैपायनः ततः 28 संख्या इयं कथिता या मया श्रुता। कृष्णद्वैपायनात् प्रोक्तं पुराणं च मया श्रुतं श्रीमद्भागवतं पुण्यं सर्वदुःखोगनाशनं कामदं मोक्षदं चैव वेदार्थ परिबृंहितं सर्व आगम रस आरामं मुमुक्षूणां सदा प्रियं व्यासेन कृत्वातिशुभं पुराणं शुकाय पुत्राय महात्मने यत् वैराग्ययुक्ताय च पाठितं वै विज्ञाय चैव अरणिसंभवाय श्रुतं मया तत्र तथा गृहीतं यथार्थवत् व्यासमुखात् मुनीन्द्राः पुराणगुह्यं सकलं समेतं गुरोः प्रसादात् करुणानिधेश्च सूतेन पृष्ठः सकलं जगाद द्वैपायनः तत्र पुराणगुह्यम् अयोनिजेन अद्भुतबुद्धिना वै श्रुतं मया तत्र महाप्रभावं श्रीमद्भागवत अमर अंग्रिप फल आस्वाद आदरः सत्तमाः संसार अर्णव दुर्विगाह्य सलिलं संतर्तुकामः शुकः नाना आज्ञान रसालयं श्रुतिपुटैः प्रेम्णा अशृणोत् अद्भुतं तत्श्रुत्वा न विमुच्येत कलिभयात् एवं विदः कः क्षितौ पापीयानपि वेदधर्मरहितः स्व आचारहीन आशयः व्याजेनापि शृणोति यः परम् इदं श्रीमत्पुराणोत्तमं भुक्त्वा भोगकलापमत्र विपुलं देहावसाने अचलं योगिप्राप्यम् अवाप्नुयात् भगवती नामाङ्कितं सुन्दरम् या निर्गुणा हरिहरादिभिः अपि अलभ्या विद्या सतां प्रियतमा अथ
समाधिगम्या सा तस्य चित्तकुहरे प्रकरोति भावं यः संशृणोति सततं तु सती पुराणं सम्प्राप्य मानुषभवं सकल अङ्गयुक्तं पोतं भवार्णवज्जल उत्तरणाय कामं सम्प्राप्य वाचकमहो न शृणोति मूढः स वञ्चितः अत्र विधिना सुखदं पुराणं यप्राप्य कर्णयुगलं पटुमान मानुषत्वे रागी शृणोति सततं च पर अपवादान् सर्वार्थदं रसनिधिं विमलं पुराणं नष्टः कुतो नु शृणुते भुवि मन्दबुद्धिः इति श्रीमद् देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां प्रथमस्कन्धे पुराणवर्णन पूर्वक तत्तत् युगीय व्यास वर्णनं नाम तृतीयोऽध्यायः। श्री जगदम्बार्पणमस्तु। अथ चतुर्थोऽध्यायः। ऋषय ऊचुः सौम्य व्यासस्य भार्यायां कस्यां जातः सुतः शुकः कथं वा कीदृशः येन पठितेयं सुसंहिता अयो निजः त्वया प्रोक्तः तथा च अरनिजः शुकः सन्देहो अस्ति महान् तत्र कथय अद्य महामते गर्भयोगी श्रुतः पूर्वं शुकः नाम महातपाः कथं च पठितं तेन पुराणं बहुविस्तरं सूत उवाच पुरा सरस्वती तीरे व्यासः सत्यवती सुतः आश्रमे कलविङ्कौ तु दृष्ट्वा विस्मयम् आगतः जातमात्रं शिशुं नीडे मुक्तम् अण्डान् मनोहरं ताम् आस्यं शुभसर्वाङ्गं ताम्र आस्यं शुभसर्वाङ्गं पिच्च अङ्कुरविवर्जितं तौ तु भक्ष्यार्थम् अत्यन्तं रतौ श्रमपरायणौ शिशोः चुञ्चुपुटे भक्ष्यं क्षिपन्तौ च पुनः पुनः अंगेन अंगानि बालस्य घर्षयन्तौ मुदान्वितौ चुम्बन्तौ च मुखं प्रेम्णा कलविङ्कौ शिशोः शुभं वीक्ष्य प्रेम अद्भुतं तत्र बाले छटकयोः तथा व्यासः चिन्तातुरः कामं मनसा सम् अचिन्तयत् तिरश्चामपि यत् प्रेम पुत्रे सम् अभिलक्ष्यते किं चित्रं यन्मनुष्याणां सेवाफलम् अभीप्सतां किम् एतौ छटकौ च अस्य विवाहं सुखसाधनं विरच्य सुखिनौ स्यातां दृष्ट्वा वध्वा मुखं शुभम् अथवा वार्धके प्राप्ते परिचर्यां करिष्यति पुत्रः परमधर्मिष्ठः पुण्यार्थं कलविङ्कयोः अर्जयित्वा अथवा द्रव्यं पितरौ तर्पयिष्यति अथवा प्रेतकार्याणि करिष्यति यथाविधि अथवा किं गयाश्राद्धं गत्वा संवितरिष्यति नील उत्सर्गं विधिवत् प्रकरिष्यति बालकः संसारे अत्र सम् आख्यातं सुखानाम् उत्तमं सुखं पुत्रगात्र परिष्वङ्गः लालनं च विशेषतः अपुत्रस्य गतिः नास्ति स्वर्गः नैव च पुत्रात् अन्यतरात् नास्ति परलोकस्य साधनं पुत्रात् अन्यतरत् नास्ति परलोकस्य साधनं मन्वादिभिश्च मुनिभिः धर्मशास्त्रेषु भाषितं पुत्रवान् स्वर्गम् आप्नोति न अपुत्रस्तु कथञ्चन दृश्यते अत्र समक्षं तत् न अनुमानेन साध्यते पुत्रवान् मुच्यते पापात् आप्तवाक्यं च शाश्वतम् आतुरे मृत्युकाले अपि भूमिशय्यागतः नरः करोति मनसा चिन्तां दुःखितः पुत्रवर्जितः धनं मे विपुलं गेहे पात्राणि विविधानि च मन्दिरं सुन्दरं च एतत् को अस्य स्वामी भविष्यति मृत्युकाले मनस्तस्य दुःखेन भ्रमते यतः अतो अस्य दुर्गतिः नूनं भ्रान्तचित्तस्य सर्वथा एवं बहुविधां चिन्तां कृत्वा सत्यवती सुतः निःश्वस्य बहुधा च उष्णं विमनाः बभूवः विचार्य मनसा अत्यर्थं कृत्वा मनसि निश्चयं जगाम च तपस्तप्तुं मेरुपर्वतसन्निधौ मनसा चिन्तयामास कं देवं सम् उपास्महे वरप्रदाननिपुणं वाञ्छित अर्थप्रदं तथा विष्णुं रुद्रं सुरेन्द्रं वा ब्रह्माणं वा दिवाकरं गणेशं कार्तिकेयं च पावकं वरुणं तथा एवं चिन्तयतः तस्य नारदः मुनिसत्तमः यदृच्छया समायातः
वीणापाणिः समाहितः तं दृष्ट्वा परमप्रीतः व्यासः सत्यवतीसुतः कृत्वा अर्घ्यम् आसनं दत्त्वा पप्रच्छ कुशलं मुनिं श्रुत्वा अथ कुशलप्रश्नं पप्रच्छ मुनिसत्तमः चिन्तातुरो असि कस्मात् त्वं द्वैपायन वदस्व मे। व्यास उवाच अपुत्रस्य गतिः नास्ति न सुखं मानसे यतः तदर्थं दुःखितः च अहं चिन्तयामि पुनः पुनः तपसा तोषयामि अद्य खं देवं वाञ्छितार्थदम् इति चिन्तातुरो अस्मि अद्य त्वाम् अहं शरणं गतः। सर्वज्ञो असि महर्षे त्वं कथय आशु कृपानिधे खं देवं शरणं यामि यो मे पुत्रं प्रदास्यति। सूत उवाच इति व्यासेन पृष्टः तु नारदो वेदवित् मुनिः उवाच परया प्रीत्या कृष्णं प्रति महामनाः। नारद उवाच पाराशर्य महाभाग यत्त्वं पृच्छसि मामिह तमेव अर्थं पुरा पृष्टः पित्रा मे मधुसूदनः। ध्यानस्थं च हरिं दृष्ट्वा पिता मे विस्मयं गतः पर्यपृच्छत देवेशं श्रीनाथं जगदपतिं कौस्तुभ उद्भासितं दिव्यं शङ्खचक्र गदाधरं पीताम्बरं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं कारणं सर्वलोकानां देवदेवं जगद्गुरुं वासुदेवं जगन्नाथं तप्यमानं महत्तपः। ब्रह्मोवाच देवदेव जगन्नाथ भूतभव्य भवत्प्रभो तपश्चरसि कस्मात् त्वं किं ध्यायसि जनार्दन विस्मयो अयं मम अत्यर्थं त्वं सर्वजगतां प्रभुः ध्यानयुक्तो असि देवेश किं च चित्रम् अतः परं त्वन्नाभिकमलात् जातः कर्ता अहम् अखिलस्य त्वत्तः कोऽपि अधिकः अस्ति अत्र तं देवं ब्रूहि मापते। जानामि अहं जगन्नाथ त्वाम् आदिः सर्वकारणं कर्ता पालयिता हर्ता समर्थः सर्वकार्यकृत् इच्छयामि ते महाराज सृजामि अहम् इदं जगत् हरः संहरते काले सोऽपि ते वचने सदा। सूर्यः भ्रमति च आकाशे वायुर्वाति शुभाशुभः अग्निः तपति पर्जन्यः वर्षति ईश त्वद् आज्ञया त्वं तु ध्यायसि खं देवं संशयो अयं महान् मम त्वत्तः परं न पश्यामि देवं वै भुवनत्रये कृपां कृत्वा वदस्व अद्य भक्तो अस्मि तव सुव्रत महतां नैव गोप्यं हि प्रायः किञ्चित् इति स्मृतिः। तच्छ्रुत्वा वचनं तस्य हरिः आह प्रजापतिं शृणुष्व एकमना ब्रह्मन् त्वां ब्रवीमि मनोगतं यद्यपि त्वां शिवं मां च स्थितिसृष्टि अन्तकारणं ते जानन्ति जनाः सर्वे स देव असुर मानुषाः सृष्टा त्वं पालकश्च अहं हरः संहारकारकः कृताः शक्त्या इति संतर्कः क्रियते वेदपारगैः जगत्सञ्जनने शक्तिः त्वयि तिष्ठति राजसी सात्विकी मयि रुद्रे च तामसी परिकीर्तिता तया विरहितः त्वं न तत्कर्मकरणे प्रभुः न अहं पालयितुं शक्तः संहर्तुं न अपि शङ्करः तद् अधीना वयं सर्वे वर्तामः सततं विभो प्रत्यक्षे च परोक्षे च दृष्टान्तं शृणु सुव्रत शेषे स्वपिमि पर्यङ्के परतन्त्रः न संशयः तद् अधीनः सदा उत्तिष्ठे काले कालवशं गतः तपश्चरामि सततं तद् अधीनो अस्मि अहं यदा सदा कदाचित् सह लक्ष्म्या च विहरामि यथा सुखं कदाचित् दानवैः सार्धं सङ्ग्रामं प्रकरोमि अहं दारुणं सह देहदमनं सर्वलोकभयङ्करं प्रत्यक्षं तव धर्मज्ञ तस्मिन् एकार्णवे पुरा 5 वर्षसहस्राणि बाहुयुद्धं मया कृतं तौ कर्णबलजौ दुष्टौ दानवो मदगर्वितौ देवदेव्याः प्रसादेन निहतौ मधुकैडभौ तदा त्वया न किं ज्ञातं कारणं तु परात्परं शक्तिरूपं महाभाग किं पृच्छसि पुनः पुनः यदि इच्छः पुरुषः भूत्वा विचरामि महार्णवे कच्छपः कोलसिंहश्च वामनश्च युगे युगे न कस्य अपि प्रियः लोके तिर्यग्योनिषु संभवः न अभवं स्वेच्छया वामवराहादिषु योनिषु विहाय लक्ष्म्या सह संविहारं को याति मत्स्यादिषु हीनयोनिषु शय्यां च मुक्त्वा गरुडासनस्थः करोमि युद्धं विपुलं स्वतन्त्रः स पुरापुरस्ते अज
शिरोमदीयं गतं स्खलनात् क्व चापि त्वया तदा वाजिशिरः गृहीत्वा संयोजितं शिल्पिवरेण भूयः हय आननो अहं परिकीर्तितश्च प्रत्यक्षमेतत् तव लोककर्तः विडम्बना इयं किल लोकमध्ये कथं भवेत् आत्मपरः यदि स्याम् तस्मात् न अहं स्वतन्त्रः अस्मि शक्ति अधीनः अस्मि सर्वथा तामेव शक्तिं सततं ध्यायामि च निरन्तरं न अतः परं किञ्चित् जानामि कमलोद्भव नारद उवाच इत्युक्तं विष्णुना तेन पद्मयोने हेतुसन्निधौ तेन चापि अहम् उक्तो अस्मि तथैव मुनिपुङ्गव तस्मात् त्वमपि कल्याण पुरुषार्थ आप्तिहेतवे असंशयं हृदम्बोजे भज देवी पदाम्बुजं सर्वं दास्यति सा देवी यद्यत् इष्टं भवेत्तव सूत उवाच नारदेन एव मुक्तस्तु व्यासः सत्यवतीसुतः देवी पादाब्जनिष्णातः तपसे प्रययौ गिरौ इति श्रीमद्देवी भागवते महापुराणे 18 संहितायां प्रथमस्कन्धे देवी सर्वोत्तमा इति कथनं नाम चतुर्थोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पंचमोऽध्यायः। ऋषयो ऊचुः सूत अस्माकं मनः कामं मग्नं संशयसागरे यथोक्तं महदाश्चर्यं जगद्विस्मयकारकं यन्मूर्धा माधवस्यापि गतः देहात् पुनः परं हयग्रीवः ततो जातः सर्वकर्ता जनार्दनः वेदो अपि स्तौति यं देवं देवाः सर्वे यदाश्रयाः आदिदेवः जगन्नाथः सर्वकारणकारणः तस्यापि वदनं छिन्नं दैवयोगात् कथं तदा तत्सर्वं कथय आशु त्वं विस्तरेण महामते। सूत उवाच शृण्वन्तु मुनयः सर्वे सावधानाः समन्ततः चरितं देवदेवस्य विष्णोः परमतेजसः कदाचिद्दारुणं युद्धं कृत्वा देवः सनातनः 10 वर्षसहस्राणि परिश्रान्तः जनार्दन समे देशे शुभे स्थाने कृत्वा पद्मासनं विभुः अवलम्ब्य धनुः सज्यं कण्ठदेशे धरास्थितं दत्वा भारं धनुष्कोट्यां निद्राम् आप रमापतिः श्रान्तत्वाद् दैवयोगाच्च जातः तत्र अतिनिद्रितः तदा कालेन कियता देवाः सर्वे स वासवाः ब्रह्मा ईशसहिताः सर्वे यज्ञं कर्तुं उद्यताः गताः सर्वे अथ वैकुण्ठं द्रष्टुं देवं जनार्दनं देवकार्यार्थसिद्ध्यर्थं मकानाम् अधिपं प्रभुम् अदृष्ट्वा तं तदा तत्र ज्ञानदृष्ट्या विलोक्यते यत्र आस्ते भगवान् विष्णुः जग्मुः तत्र तदा सुराः ददृशुस्ते तदा ईशानं योगनिद्रावशं गतं विचेतनं विभुं विष्णुं तत्र आसन् चक्रिरे सुराः स्थितेषु सर्वदेवेषु निद्रासुप्ते जगत्पतौ चिन्तामापुः सुराः सर्वे ब्रह्मरुद्रपुरोगमाः तानुवाच ततश्चक्रः किं कर्तव्यं सुरोत्तमाः निद्राभङ्गः कथं कार्यः चिन्तयन्तु सुरोत्तमाः तमुवाच तदा शम्भुः निद्राभङ्गे अस्ति दूषणं कार्यं चैव प्रकर्तव्यं यज्ञस्य सुरसत्तमाः उत्पादिता तदा बम्री ब्रह्मणा परमेष्ठिना तया भक्षयितुं तत्र धनुषः अग्रं धरास्थितं भक्षिते अग्रे तदा निम्नं गमिष्यति शरासनं तदा निद्राविमुक्तः असौ देवदेवः भविष्यति देवकार्यं तदा सर्वं भविष्यति न संशयः स बम्रीं सन्दिदेश अथ देवदेवः सनातनः तम् उवाच तदा बम्री देवदेवस्य मापतेः निद्राभङ्गः कथं कार्यः देवस्य जगतां गुरोः निद्राभङ्गः कथाच्छेदः दम्पत्योः प्रतिभेदनं शिशुमातृविभेदश्च ब्रह्महत्या समं स्मृतं तत्कथं देवदेवस्य करोमि सुखनाशनं किं फलं भक्षणाद्देव येन पापं करोमि अहं सर्वः स्वार्थवशः लोकः कुरुते पातकं किल तस्मादहं करिष्यामि स्वार्थमेव प्रभक्षणं ब्रह्मोवाच तव भागं करिष्यामः मखमध्ये यथा शृणु तेन त्वं कुरु कार्यं नः विष्णुं बोधयमाचिरं होमकर्माणि पार्श्वे च हविः दानात्
पतिष्यति तत्ते भागं विजानीहि कुरु कार्यं त्वरान्विता। सूत उवाच इत्युक्ता ब्रह्मणा वम्रि धनुषो अग्रं त्वरान्विता चखाद संस्थितं भूमौ विमुक्ता ज्या तदा अभवत्। प्रत्यञ्चायां विमुक्तायां मुक्ता कोटिः तथा उत्तरा शब्दः समभवत् घोरः तेन त्रस्ताः सुराः तदा ब्रह्माण्डं क्षुभिदं सर्वं वसुधा कम्पिता तदा समुद्राश्च समुद्विग्नाः त्रेषुश्च जलजन्तवः बहुः वातास्तथा च उग्राः पर्वताश्च च कम्पिरे उल्क आपाता महा उत्पाताः बभूवुः दुःखशंसिनः दिशो घोरतराः च आसन् सूर्यो अपि अस्तङ्गतः अभवत्। चिन्ताम् आपुः सुरा सर्वे किं भविष्यति दुर्दिने एवं चिन्तयतां तेषां मूर्धा विष्णोः स कुण्डलः गतः स मुकुटः क्वापि देवदेवस्य तापसाः अन्धकारे तदा घोरे शान्ते ब्रह्म हरौ तदा शिरोहीनं शरीरं तु ददृशास्ते विलक्षणं। दृष्ट्वा कबन्धं विष्णोः ते विस्मिताः सुरसत्तमाः चिन्तासागरमग्नाश्च रुरुदुः शोककर्षिताः हा नाथ किं प्रभो जातम् अति अद्भुतम् अमानुषं वैशसं सर्वदेवानां देवदेव सनातन माया इयं कस्य देवस्य यया ते अद्य शिरोहृतम् उच्छेद्यः त्वम् अभेद्यः असि अप्रदाह्यः असि सर्वदा एवं गते त्वयि विभो मरिष्यन्ति च देवताः कीदृशः त्वयि नः स्नेहः स्वार्थेन एव रुदामहे न अयं विघ्नः कृतः दैत्यैः न यक्षैः न च राक्षसैः देवैः एव कृतः कस्य दूषणं च रमापते पराधीनाः सुरा सर्वे किं कुर्मः क्व व्रजाम च शरणं नैव देवेश सुराणां मूढचेतसां न च एषा सात्विकी माया राजसी न च तामसी यया चिन्नं शिरः ते अद्य माया ईशस्य जगद्गुरोः क्रन्दमानान् तदा दृष्ट्वा देवान् शिवपुरोगमान् बृहस्पतिः तदा उवाच शमयन् वेदवित्तमः रुदितेन महाभागाः क्रन्दितेन तथापि किम् उपायश्च अत्र कर्तव्यः सर्वथा बुद्धिगोचरः दैवं पुरुषकारश्च देवेश सदृशौ उभौ उपायश्च विधातव्यः दैवात् फलति सर्वथा। रुद्र उवाच दैवमेव परं मन्ये दिक् पौरुषम् अनर्थकं विष्णोः अपि शिरच्छिन्नं सुराणां चैव पश्यतां। ब्रह्मोवाच अवश्यमेव भोक्तव्यं कालेन आपादितं च यत् शुभं वापि अशुभं वापि दैवं को अतिक्रमेत् पुनः। देहवान् सुखदुःखानां भोक्ता नैव अत्र संशयः यथा कालवशात् कृतं शिरो मे शम्भुना पुरा तथैव लिङ्गपातश्च महादेवस्य शापतः तथा एव अद्य हरेः मूर्धा पतितः लवणाम्बसी। सहस्रभगसम्प्राप्तिः दुःखं चैव शचीपतेः स्वर्गाद् भ्रंशः तथा वासः कमले मानसे सरे एते दुःखस्य भोक्तारः केन दुःखं न भुज्यते संसारे अस्मिन् महाभागाः तस्मात् शोकं त्यजन्तु वै चिन्तयन्तु महामायां विद्यादेवीं सनातनीं सा विदास्यति नः कार्यं निर्गुणा प्रकृतिः परा ब्रह्मविद्यां जगद्धात्रीं सर्वेषां जननीं तथा यया सर्वमिदं व्याप्तं त्रैलोक्यं सचराचरं। सूत उवाच इत्युक्त्वा वै सुरान् वेदाः निगमान् आदिदेशः देहयुक्तान् स्थितान् अग्रे सुरकार्यार्थसिद्धये। ब्रह्मोवाच स्तुवन्तु परमां देवीं ब्रह्मविद्यां सनातनीं गूढ अङ्गीं च महामायां सर्वकार्यार्थसाधिनीं। तच्छ्रुत्वा वचनं तस्य वेदाः सर्वाङ्गसुन्दराः तुष्टुवुः ज्ञानगम्यां तां महामायां जगत्स्थितां वेदावूचुः नमो देवी महामाये विश्व उत्पत्तिकरे शिवे निर्गुणे सर्वभूतेषि मातः शङ्करकामदे त्वं भूमिः सर्वभूतानां प्राणाः प्राणवतां तथा दी श्री कान्तिः क्षमा शान्तिः श्रद्धा मेधा धृतिस्मृतिः त्वम् उद्गीते अर्धमात्रासि गायत्री
व्याहृतिः तथा जया च विजया दात्री लज्जा कीर्तिः स्पृहा दया त्वां संस्तुमोऽम्ब भुवनत्रयसंविधान दक्षां दयारससुतां जननीं जनानां विद्यां शिवां सकललोकहितां वरेण्यां वाग्बीजवासनिपुणां भवनाशकर्त्रीं ब्रह्माहरः शौरी सहस्रनेत्र वाग्वह्निसूर्या भुवन आदिनाथाः ते त्वत्कृताः सन्ति ततो न मुख्याः माता यतः त्वं स्थिरजङ्गमानां सकलभुवनमेतत् कर्तुकामा यदा त्वं सृजसि जननी देवान् विष्णुरुद्र अजमुख्यान् स्थितिलय जननं तैः कारयसि एकरूपा न खलु तव कथञ्चित् देवी संसारलेशः न ते रूपं वेत्तुं सकलभुवने कोऽपि निपुणः न नाम्नां संख्यान्ते कथितुमिह योग्यो अस्ति पुरुषः यदल्पं कीलालं कलयितुमशक्तः स तु नरः कथं पारावार आकलनचतुरः स्याद् ऋतमतिः न देवानां मध्ये भगवती तव अनन्तविभवं विजानाति एकोऽपि त्वमिह भुवन एकासी जननी कथं मिथ्या विश्वं सकलमपि च एका रचयसि प्रमाणं तु एतस्मिन् निगमवचनं देवि विहितं निरीहा एव असि त्वं निखिलजगतां कारणम् अहो चरित्रं ते चित्रं भगवती मनो नः व्यथयति कथं कारं वाच्यः सकलनिगम अगोचर गुणप्रभाव स्वं गुणप्रभावः स्वं यस्मात् स्वयमपि च न जानासि परमं कथं कारं वाच्यः सकलनिगम अगोचर गुणप्रभावः स्वं यस्मात् स्वयमपि न जानासि परमं न किं जानासि त्वं जननी मधुजित् मौलिपतनं शिवे किं वा ज्ञात्वा विविदिशसि शक्तिं मधुजितः हरेः किं वा मातः दुरिततिः एषा बलवती भवत्याः पदाब्जे भजननिपुणे क्व अस्ति दुरितम् उपेक्षा किं च इयं तव सुरसम् ऊहे अतिविषमा हरेः मूर्धनः नाशः मतमिह महा आश्चर्यजनकं महद्दुःखं मातः त्वमसि जननच्छेदकुशला न जानीमः मौलेः विघटनविलम्बः कथम् अभूत् ज्ञात्वा दोषं सकलसुरता आपादितं देवि चित्ते किं वा विष्णौ अमरजनितं दुष्कृतं पातितं ते विष्णोः वा किं स्मरजनितः कोऽपि गर्वः अतिवेगात् चेतुं मातः तव विलसितं नैव विद्मः अत्र भावं किं वा दैत्यैः समरविजितैः तीर्थदेशे सुरं ये घोरं तप्त्वा भगवति वरं लब्धवद्भिः भवत्याः अन्तर्धानं गमितमधुना विष्णुशीर्षं भवानी द्रष्टुं किं वा विगतशिरसं वासुदेवं विनोदः सिन्धोः लक्ष्म्यां रोषिता किं त्वम् आध्ये कस्माद्येनां प्रेक्षसे नाथहीनां चन्तव्यः ते स्व अंशजात अपराधः व्युत्थाप्य येन मोदितां मां कुरुष्व एते सुराः त्वां सततं नमन्ति कार्येषु मुख्याः प्रतितप्रभावाः शोकार्णवात् तारय देवी देवान् उत्थाप्य देवं सकल अधिनाथं मूर्धागतः क्व अम्बहरेः न विद्मः न अन्यो अस्ति उपायः खलु जीवने अद्य यथा सुधा जीवनकर्मदक्षा तथा जगज्जीवितदा असि देवी
सूत उवाच एवं स्तुता तदा देवी गुणातीता महेश्वरी प्रसन्ना परमा माया वेदैः स अङ्गैश्च सामगैः तानुवाच तदा वाणी च आकाशस्थ अशरीरिणी देवान् प्रति सुखैः शब्दैः जन आनन्दकरी शुभा मा कुरुद्वं सुराः चिन्तां स्वस्थाः तिष्ठन्तु च अमराः स्तुता अहं निगमैः कामं सन्तुष्टा अस्मि न संशयः यः पुमान् मानुषे लोके स्तौति एतां मामकीं स्तुतिं पठिष्यति सदा भक्त्या सर्वान् कामान् अवाप्नुयात् शृणोति वा स्तोत्रमिदं मदीयं भक्त्या त्रिकालं सततं नरो यः विमुक्तदुःखः स भवेत् सुखी च वेदोक्तमेतत् ननु वेदतुल्यं शृण्वन्तु कारणं च अद्य यद्गतं वदनं हरेः अकारणं कथं कार्यं संसारे अत्र भविष्यति उददेहे तनयां विष्णुः संस्थिताम् अन्तिके प्रियाम् उददेहे तनयां विष्णुः संस्थिताम् अन्तिके प्रियां जहास वदनं वीक्ष्य तस्याः तत्र मनोरमम् तया ज्ञातं हरिः नूनं कथं मां हसति प्रभुः विरूपं हरिणा दृष्टं मुखं मे केन हेतुना विनापि कारणेन अद्य कथं हास्यस्य सम्भवः सपत्नीव कृता तेन मन्ये अन्या वरवर्णिनी ततः कोपयुता जाता महालक्ष्मी तमोगुणा तामसी तु तदा शक्तिः तस्या देहे समाविशत् केनचित् कालयोगेन देवकार्यार्थसिद्धये प्रविष्टा तामसी शक्तिः तस्या देहे अतिदारुणा तामस्या आविष्टदेहा सा चुकोप अतिशयं तदा शनकैः सम उवाच इदं पततु ते शिरः स्त्रीस्वभावाच्च भावित्वात् कालयोगात् विनिर्गतः अविचार्य तदा दत्तः शापः स्वसुखनाशनः सपत्नीसम्भवं दुःखं वैधव्यात् अधिकं तु इति विचिन्त्य मनसा इत्युक्तं तामसी शक्ति योगतः अनृतं साहसं माया मूर्खत्वम् अतिलोभता अशौचं निर्दयत्वं च स्त्रीणां दोषाः स्वभावजाः स शीर्षं वासुदेवं तं करोमि अद्य यथा पुरा शिरो अस्य शापयोगेन निमग्नं लवण अम्बुदौ अन्यच्च कारणं किञ्चित् वर्तते सुरसप्तमाः भवतां च महत्कार्यं भविष्यति न संशयः पुरा दैत्यः महाबाहुः हयग्रीवः अतिविश्रुतः तपश्चक्रे सरस्वत्याः तीरे परमदारुणं जपन् एकाक्षरं मन्त्रं माया बीजात्मकं मम निराहारः जितात्मा च सर्वभोगविवर्जितः ध्यायन् मां तामसीं शक्तिं सर्वभूषणभूषितां एवं वर्षसहस्रं च तपश्चक्रे अतिदारुणं तदा अहं तामसं रूपं कृत्वा तत्र समागता दर्शने पुरतः तस्य ध्यायतं तत्तेन यादृशम् सिंह उपरि स्थिता तत्र तम् अवोचं दयान्विता वरं ब्रूहि महाभाग ददामि तव सुव्रत इति श्रुत्वा वचः देव्याः दानवः प्रेमपूरितः प्रदक्षिणं प्रणामं च चकार त्वरितः तदा दृष्ट्वा रूपं मदीयं स प्रेम उत्फुल्लविलोचनः हर्ष अश्रुपूर्णनयनः तुष्टाव स च मां तदा हयग्रीव उवाच नमो देवे महामाये सृष्टिस्थिति अंतकारिणी भक्त अनुग्रह चतुरे कामदे मोक्षदे शिवे धरा अम्बु तेज पवन के पंचानां च कारणं त्वं गन्धरसरूपाणां कारणं स्पर्श शब्दयोः घ्राणं च रसना चक्षुः त्वक् श्रोत्रम् इन्द्रियाणि च कर्मेन्द्रियाणि च अन्यानि त्वत्तः सर्वं महेश्वरी देवी उवाच किं ते अभीष्टं वरं ब्रूहि वाञ्छितं यद् ददामि तत् परितुष्टास्मि भक्त्या ते तपसा च अद्भुतेन च हयग्रीव उवाच यथा मे मरणं मातः न भवेत् तथा कुरु भवेयम् अमरः योगी तथा अचेयः सुरासुरैः देवी उवाच जातस्य हि ध्रुवं मृत्युः ध्रुवं जन्ममृतस्य च मर्यादा च ईदृशी लोके भवेत् च कथमन्यथा एवं त्वं निश्चयं कृत्वा मरणे राक्षसोत्तम वरं वरय च इष्टं ते विचार्य मनसा किल हयग्रीव उवाच हयग्रीवाच मे मृत्युः
न अन्यस्मात् जगदम्बिके इति मे वाञ्छितं कामं पूरयस्व मनोगतं। देवी उवाच गृहं गच्छ महाभाग कुरु राज्यं यथा सुखं हयग्रीवात् ऋते मृत्युः न ते नूनं भविष्यति इति दत्त्वा वरं तस्मै अन्तर्धानं गता तदा मुदं परमिकां प्राप्य सोऽपि स्वभवनं गतः स पीडयति दुष्टात्मा मुनीन् वेदांश सर्वशः न कोऽपि विद्यते तस्य हन्त अद्य भुवनत्रये तस्माशीर्षं हयस्य अस्य सम् उद्धृत्य मनोहरं देहे अत्र विशिरः विष्णोः त्वष्टा संयोजयिष्यति। हयग्रीवः अथ भगवान् हनिष्यति तम् आसुरं पापिष्ठं दानवं क्रूरं देवानां हितकाम्यया। सूत उवाच एवं सुरान् तदा आभाष्य शर्वाणि विररामः। देवाः तदा अतिसन्तुष्टाः तम् ऊचुः देवशिल्पिनं। देवा ऊचुः कुरु कार्यं सुराणां वै विष्णोः शीर्ष अभियोजनं। दानवप्रवरं दैत्यं हयग्रीवः हनिष्यति। सूत उवाच इति श्रुत्वा वचस्तेषां त्वष्टा च अतित्वरान्वितः वाजिशीर्षं चकर्त आशु खड्गेन सुरसन्निधौ। विष्णोः शरीरे तेन आशु योजितं वाजिमस्तकं। हयग्रीवः हरिः जातः महामायाप्रसादतः। कियता तेन कालेन दानवः मददर्पितः निगतः तरसा संख्ये देवानां रिपुः ओजसा। य इदं शुभमाख्यानं शृण्वन्ति भुवि मानवाः सर्वदुःखविनिर्मुक्ताः ते भवन्ति न संशयः। महामाया चरित्रं च पवित्रं पापनाशनं पठतां शृण्वतां चैव सर्वसम्पत्तिकारकम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे हयग्रीव अवतारकथनं नाम पञ्चमोऽध्यायः। श्रीजगदम्बार्पणमस्तु। जगदम्बिकायै नमः। अथ षष्ठोऽध्यायः। ऋषय ऊचुः सौम्य यच्च त्वया प्रोक्तं शौरेः युद्धं महार्णवे मधुकैडवयोः सार्धं 5 वर्षसहस्रकं कस्मात् तौ द्वानवौ जातौ तस्मिन् एकार्णवे जले महावीर्यौ दुरादर्शौ देवैः अभिसुदुर्जयौ कथं तौ असुरौ जातौ कथं च हरिणा हतौ तद् आचक्ष्व महाप्राज्ञा चरितं परम अद्भुतं श्रोतुकामाः वयं सर्वे त्वं भक्ता च बहुश्रुतः दैवाच्च अत्रैव सञ्जातः संयोगश्च तथा आवयोः मूर्खेण सह संयोगः विषात् अपि सुदुर्जरः विज्ञेन सह संयोगः सुधारस समः स्मृतः जीवन्ति पशवः सर्वे खादन्ति मेघयन्ति च जानन्ति विषयाकारं व्यवाय सुखम् अद्भुतं न तेषां सतसज्ञानं विवेकः न च मोक्षतः पशुभिः ते समाज्ञेया येषां न श्रवण आदरः मृगाद्याः पशवः केचित् जानन्ति श्रावणं सुखम् अश्रोत्राः फणिनश्चैव मुमुहुः नादपानतः पञ्चानाम् इन्द्रियाणां वै शुभे श्रवणदर्शने श्रवणात् वस्तु विज्ञानं दर्शनात् चित्तरञ्जनं श्रवणं त्रिविधं प्रोक्तं सात्विकं राजसं तथा तामसं च महाभाग सुज्ञा उक्तं निश्चय अन्वितं सात्विकं वेदशास्त्रादि साहित्यं चैव राजसं तामसं तद्वार्ता च परदोषप्रकाशनं सात्विकं त्रिविधं प्रोक्तं यज्ञवद्भिश्च पंडितैः प्राज्ञवद्भिश्च पंडितैः उत्तमं मध्यमं चैव तथा एव अधमम् इति उत उत्तमं मोक्षफलदं स्वर्गदं मध्यमं तदा अधमं भोगदं प्रोक्तं निर्णीय विदितं बुधैः साहित्यं चैव त्रिविधं स्वीयायां च उत्तमं स्मृतं मध्यमं वारयोषायां परोडायां तथा अधमं तामसं त्रिविधं ज्ञेयं विद्वद्भिः शास्त्रदर्शिभिः आततायिनी युद्धं यत्तद् उत्तमम् उदाहृतं मध्यमं चापि विद्वेषात् पाण्डवानां तथा अरिभिः अधमं निर्निमित्तं तु विवादे कलहे तथा तदत्र श्रवणं मुख्यं पुराणस्य महामते बुद्धिप्रवर्धनं पुण्यं ततः पापप्रणाशनं तद् आख्याहि महाबुद्धे कथां पौराणिकीं शुभां श्रुतां द्वैपायनात् पूर्वं सर्व अर्थस्य प्रसादिनीम्। सूत उवाच
यूयं धन्याः महाभागाः धन्यो अहं पृथिवीतले येषां श्रवणबुद्धिश्च ममापि कथने किल पुरा च एकार्णवे जाते विलीने भुवनत्रये शेषपर्यङ्कसुप्ते च देवदेवे जनार्दने विष्णुकर्णमूल उद्भूतौ दानवौ मधुकैडभौ महाबलौ च तौ दैत्यौ विवृद्धौ सागरे जले क्रीडमानौ स्थितौ तत्र विचरन्तौ इतस्ततः तौ एकदा महाकायौ क्रीडासक्तौ महार्णवे चिन्तामवापतुः चित्ते भ्रातरौ इव संस्थितौ न अकारणं भवेत् कार्यं सर्वत्र एषा परम्परा आधेयं तु विना आधारं न तिष्ठति कथञ्चन आधेयभावस्तु भाति नः चित्तगोचरः क्व तिष्ठति जलं च इदं सुखरूपं सुविस्तरं केन सृष्टं कथं जातं मग्नौ आवौ जले स्थितौ आवां वा कथमुत्पन्नौ केन वा उत्पादितौ उभौ पितरौ क्व इति विज्ञानं न अस्ति कामं तथा आवयोः सूत उवाच एवं कामयमानौ तौ जग्मतुः न विनिश्चयम् उवाच कैटभः तत्र मधुं पार्श्वे स्थितं जले कैडभ उवाच मदो वाम् अत्र सलिले स्थातुं शक्तिः महाबला वर्तते भ्रातः अचला कारणं साहि मेवता तया तदमिदं तोयं तद् आधारं च तिष्ठति सा एव परमा देवी कारणं च तथा आवयोः एवं विबुध्यमानौ तौ चिन्ताविष्टौ यदा असुरौ तदा आकाशे श्रुतं ताभ्यां वाग्बीजं सुमनोहरं गृहीतं च ताभ्यां तस्या अभ्यासः दृढकृतः तदा सौदामिनी दृष्टा ताभ्यां केच उत्थिता शुभा ताभ्यां विचारितं तत्र मन्त्रो अयं न अत्र संशयः तथा ध्यानम् इदं दृष्टं गगने सा गुणं किल निराहारौ जित आत्मानौ तन्मनस्कौ समाहितौ बभूवतुः विचिन्त्य एवं जपध्यानपरायणौ एवं वर्षसहस्रं तु ताभ्यां तप्तं महत्तपः प्रसन्ना परमा शक्तिः जाता सा परमातयोः किन्नौ तौ दानवौ दृष्ट्वा तपसे कृतनिश्चयौ तयोः अनुग्रहार्थाय वागुवाच अशरीरिणी वरं वाञ्छितं दैत्यौ ब्रूतं परमसम्मतं ददामि परितुष्टास्मि युवयोः तपसा किल सूत उवाच इति श्रुत्वा तु ताम्बाणीं दानवौ ऊचतुः तदा स्वेच्छया मरणं देवी वरं नौ देहि श्रुवते वागुवाच वाञ्छितं मरणं दैत्यौ भवेत् वां मत्प्रसादतः अजेयौ देवदैत्यश्च भ्रातरो न अत्र संशयः सूत उवाच इति दत्तवरौ देव्या दानवौ मददर्पितौ चक्रतुः सागरे क्रीडां यादो गणसमन्वितौ कालेन कियता विप्राः दानवाभ्यां यदृच्छया दृष्टः प्रजापतिः ब्रह्मा पद्मासनगतः प्रभुः दृष्ट्वा तु मुदितौ आस्तां युद्धकामो महाबलौ तम् ऊचतुः तदा तत्र युद्धं नौ देहि सुव्रत नो चेत् पद्मं परित्यज्य यथेष्टं गच्छमाचिरं यदि त्वं निर्बलश्चासि क्वा योग्यं शुभम् आसनं वीरभोग्यम् इदं स्थानं कातरो असि त्यज आशु वै तयोः इति वचः श्रुत्वा चिन्तामाप प्रजापतिः दृष्ट्वा च बलिनौ वीरौ किं करोमि इति तापसः चिन्ताविष्टः तदा तस्थौ चिन्तयन् मनसा तदा इति श्रीमद्देवी भागवते महापुराणे 18 संहितायां प्रथमस्कन्धे मतुकैडभयोः युद्ध उद्योगवर्णनं नाम 6ोऽध्यायः श्रीजगदम्बार्पणमस्तु। अथ 7मोऽध्यायः सूत उवाच तौ वीक्ष्य बलिनो ब्रह्मा तदा उपायान् अचिन्तयत् सामधानभिदादींश्च युद्धान्तान् सर्वतन्त्रवित् न जाने अहं बलं नूनम् एतयोः वा यथा तथम् अज्ञाते तु बले कामं नैव युद्धं प्रशस्यते स्तुतिं करोमि चेत् अद्य दुष्टयोः मदमत्तयोः प्रकाशितं भवेत् नूनं निर्बलत्वं मया स्वयं वदिष्यति तदा एका अपि वदिष्यति तदा एकः अपि निर्बलत्वे प्रकाशिते दानं नैव अद्य योग्यं वा
वेदः कार्यो मया कथं विष्णुं प्रबोधयामि अद्य शेषे सुप्तं जनार्दनं चतुर्भुजं महावीर्यं दुःखः स भविष्यति इति सञ्चिन्त्य मनसा पद्मनाळगतः अब्जजः जगाम शरणं विष्णुं मनसा दुःखनाशकं तुष्टावबोधनार्थं तं शुभैः सम्बोधनैः हरिं नारायणं जगन्नाथं निस्पन्दं योगनिद्रया ब्रह्मोवाच दीननाथ हरे विष्णु वामन उत्तिष्ठ माधव भक्तार्तिहृत् हृषिकेश सर्व आवास जगत्पते अन्तर्यामिन् न मे आत्मन् वासुदेव जगत्पते दुष्ट अरिनाशन एकाग्रचित्त चक्रगदाधर सर्वज्ञ सर्वलोकेश सर्वशक्तिसमन्वित उत्तिष्ठ उत्तिष्ठ देवेश दुःखनाशन पाहि माम् विश्वंबर विशालाक्ष पुण्यश्रवणकीर्तन जगद्योने निराकार सर्गस्थिति अंतकारकः इवौ द्वैतौ महाराज हन्तु कामौ मद उद्धतौ न जानासि अखिल आधार कथं मां संकटे गतम् उपेक्षसे अति दुःखार्थं यदि मां शरणं गतं पालकत्वं महाविष्णो निराधारं भवेत् ततः एवं स्तुतोऽपि भगवान् न बुबोध यदा हरिः योगनिद्रा समाक्रान्तः तदा ब्रह्मा हि अचिन्तयत् नूनं शक्तिसमाक्रान्तः विष्णुः निद्रावशं गतः जजागार न धर्मात्मा किं करोमि अद्य दुःखितः हन्तु कामौ उभौ प्राप्तौ दानवौ मदगर्वितौ किं करोमि क्व गच्छामि नास्ति मे शरणं क्वचित् इति सञ्चिन्त्य मनसा निश्चयं प्रतिपद्य च तुष्टावयोगनिद्रां ताम् एकाग्रहृदयस्थितः विचार्य मनसा अपि एवं शक्तिः मे रक्षणे क्षमा यया हि अचेतनः विष्णुः कृतः अस्ति स्पन्दवर्जितः वियसुः यथा न जानाति गुणान् शब्दादिकान् इह तथा हरिः न जानाति निद्रां मीलितलोचनः न जहाति यतः निद्रां बहुधा संस्तुतोऽपि असौ मन्येन अस्य वशे निद्रया अयं वशीकृतः यो यस्य वशमापन्नः स तस्य किङ्करः किल तस्माच्च योगनिद्रा इयं स्वामिनी मापतेः हरेः सिन्धुजाया अपि वशे यया स्वामी वशीकृतः नूनं जगत् इदं सर्वं भगवत्या वशीकृतम् अहं विष्णुः तथा शम्भुः सावित्री च रमापि उमा सर्वे वयं वशे यस्याः न अत्र किञ्चित् विचारणा हरिः अपि अवशः शेते यथा अन्यः प्राकृतो जनः यया अभिभूतः का वार्ता किल अन्येषां महात्मनां स्तौमि अद्य योगनिद्रां वै यया मुक्तः जनार्दनः घटयिष्यति युद्धे च वासुदेवः सनातनः इति कृत्वा मतिं ब्रह्म पद्मनाळस्थितः तदा तुष्टावयोगनिद्रां तां विष्णोः अङ्गेषु संस्थितां ब्रह्मोवाच देवी त्वमस्य जगतः किल कारणं हि ज्ञातं मया सकलवेदवचोभिः अम्ब यद्विष्णुः अपि अखिललोकविवेककर्ता निद्रावशं च गमितः पुरुषोत्तमो अद्य को वेदते जननिमोहविलासलीलां मूढोऽस्मि अहं हरिः अयं विवशश्च शेते ईदृक्तया सकलभूतमनोनिवासे विद्वत्तमः विबुधकोटिषु निर्गुणायाः सांख्या वदन्ति पुरुषं प्रकृतिं च यां तं चैतन्यभावरहितां जगतश्च कर्त्रीं किं तादृशा असि कथम् अत्र जगन्निवासः चैतन्यता विहितः त्वया अद्य नाट्यं तनोषि सगुणा विविधप्रकारं नो वेति कोऽपि तव कृत्यविधानयोग्यं ध्यायन्ति यां मुनिगणाः नियतं त्रिकालं सन्ध्या इति नाम परिकल्प्य गुणान् भवानी बुद्धिर्हि बोधकरणा जगतां सदा त्वं श्रीश्च असि देवी सततं सुखदासुराणां कीर्तिस्तदा मतिधृति किल कान्तिरेव श्रद्धारतिश्च सकलेषु जनेषु मातः न अतः परं किल वितर्कशतैः प्रमाणं प्राप्तं मया यदिह दुःखगतिं गतेन
त्वं च अत्र सर्वजगतां जननी इति सत्यं निद्राळुतां वितरता हरिणा अत्र दृष्टं त्वं देवि वेदविदुषामपि दुर्विभाव्या वेदोऽपि नूनम् अखिल अर्थतया न वेद यस्मात् त्वद् उद्भवम् असौ श्रुतिः आप्नुवान् प्रत्यक्षमेव सकलं तव कार्यमेतत् कस्ते चरित्रमखिलं भुवि वेद धीमान् न अहं हरिः न च भवः न सुराः तथा अन्ये ज्ञातुं क्षमाश्च मुनयः न मम आत्मजाश्च दुर्वाच्य एव महिमा तव सर्वलोके यज्ञेषु देवि यदि नामनते वदन्ति स्वाहा इति वेदविदुषः हवने कृतेऽपि न प्राप्नुवन्ति सततं मखभागधेयं देवाः त्वमेव विबुधेषु अपि वृत्तिदा असि त्राता वयं भगवती प्रथमं त्वया वै देवारिसम्भवभयात् अधुना तथैव भीतोऽस्मि देवि वरदे शरणं गतोऽस्मि घोरं निरीक्ष्य मधुना सह कैडवं च नो वेति विष्णुः अधुना मम दुःखमेतत् जाने त्वया आत्मविवशीकृतदेहयष्टिः मुञ्च आदिदेवम् अथवा जहि दानवेन्द्रौ यद्रोचते तव कुरुष्व महानुभावे जानन्ति ये न तव देवि परं वा प्रभावं ध्यायन्ति ते हरिहरौ अपि मन्दचित्ताः ज्ञातं मयाद्य जननी प्रकटं प्रमाणं यद्विष्णुः अपि अतितरां विवेश अथ शेते विवशः अथ शेते सिन्धु उद्भव अपि न हरिं प्रतिबोधितुं वै शक्तापतिं तव वशानुगम् अद्य शक्त्या मन्ये त्वया भगवती प्रसवं रमापि प्रस्वापिता न बुबुधे विवशीकृता इव धन्याः ते एव भुवि भक्तिपराः तव अङ्ग्रौ त्यक्त्वा अन्यदेव भजनं त्वयि लीनभावाः कुर्वन्ति देवि भजनं सकलं निकामं ज्ञात्वा समस्तजननीं किल कामधेनुं दीकान्ति कीर्ति शुभवृत्ति गुणादयः ते विष्णोः गुणाः तु परिहृत्य गताः क्व च अद्य बन्धीकृतः हरिः असौ ननु निद्रया अत्र शक्त्या तव एव भगवती अतिमानवत्याः त्वं शक्तिरेव जगतामखिलप्रभावा त्वन्निर्मितं च सकलं खलु भावमात्रं त्वं क्रीडसे निजविनिर्मितमोहजाले नाट्ये यथा विहरते स्वकृते नटो वै विष्णुः त्वया प्रकटितः प्रथमं युगादौ दत्ता च शक्तिः अमला खलु पालनाय त्रातं च सर्वमखिलं विवशीकृतो अद्य यद्रोचते तव तथा अम्ब करोषि नूनं सृष्ट्वा अत्र मां भगवती प्रविनाशितुं चेत् इच्छास्ति ते कुरु दयां परिहृत्य मौनं कस्मातिमौ प्रकटितौ किलकालरूपौ यद्वा भवानी हसितुं नु किम् इच्छसे मां ज्ञातं मया तव विचेष्टितमद्भुतं वै कृत्वा अखिलं जगदिदं रमसे स्वतन्त्रा लीनं करोषि सकलं किल मां तथैव हन्तुं त्वमिच्छसि भवानि किमत्र चित्रं कामं कुरुष्व वदमद्य ममैव मातः दुःखं न मे मरणजं जगदम्बिके अत्र कर्ता त्वया एव विहितः प्रथमं च स च अयं दैत्य आहतः अथ मृतः इति अयशः गरिष्ठम् उत्तिष्ठ देवि कुरुरूपम् इह अद्भुतं त्वं मां वा तु इमौ जहि यथा इच्छसि बाललीले नो चेत् प्रबोधय हरिं निघनेतीमौ यः त्वत्साध्यमेतत् अखिलं किल कार्यजातं सूत उवाच एवं स्तुता तदा देवी तामसी एवं स्तुता तदा देवी तामसी तत्र वेदसा निःसृत्य हरिदेहातो संस्थिता पार्श्वतः तदा त्यक्त्वा अङ्गानि च सर्वाणि विष्णोः अतुलतेजसः निर्गता योगनिद्रासा नाशाय च तयोः तदा विस्पन्दितशरीरो असौ यदा जातो जनार्दनः दाता परमिकां प्राप्तो मुदं दृष्ट्वा हरिं ततः इति श्रीमद्भागवते महापुराणे अष्टादशसहस्र्यां संहितायां प्रथमस्कन्धे विष्णुप्रबोधो नाम सप्तमोऽध्यायः। श्रीजगदम्बार्पणमस्तु। अथ अष्टमोऽध्यायः। ऋषे ऊचुः सन्देहो अत्र महाभाग कथायां तु महाद्भुतः वेदशास्त्रपुराणैश्च निश्चितं तु सदा बुधैः ब्रह्मा विष्णुश्च रुद्रश्च त्रयः देवाः सनातनाः न अतः परतरं किञ्चित् ब्रह्माण्डे अस्मिन् महामते ब्रह्मा सृजति लोकान् वै विष्णुः पाति अखिलं जगत् रुद्रः संहर्ते काले त्रय एते अत्र कारणम् एका मूर्तिः त्रयः देवाः ब्रह्मा विष्णुमहेश्वराः
रजसत्त्वतमोभिश्च संयुताः कार्यकारकाः तेषां मध्ये हरिः श्रेष्ठः माधवः पुरुषोत्तमः आदिदेवः जगन्नाथः समर्थः सर्वकर्मसु न अन्य कोऽपि समर्थो अस्ति विष्णोः अतुलतेजसः स कथं स्वापितः स्वामी विवशः योगमायया क्व गतं यस्य विज्ञानं जीवचः चेष्टितं कुतः सन्देहो अयं महाभाग कथयस्व यथा शुभं का सा शक्तिः पुरा प्रोक्ता यया विष्णुः जितः प्रभुः कुतो जाता कथं शक्ता का शक्तिः वद सुव्रत यस्तु सर्वेश्वरः विष्णुः वासुदेवः जगद्गुरुः परमात्मा परानन्दः सच्चिदानन्दविग्रहः सर्वकृत् सर्वभृत् स्रष्टा वीरजः सर्वगः शुचिः स कथं निद्रया नीतः परतन्त्रः परात्परः एतद् आश्चर्यभूतः हि सन्देहः न परन्तप छिन्दी ज्ञान असिना सूत व्यास शिष्य महामते सूत उवाच कः सन्देहं विनत्ति येनं त्रैलोके सचराचरे मुह्यन्ति मुनयः कामं ब्रह्मपुत्राः सनातनाः नारदः कपिलश्चैव प्रश्ने अस्मिन् मुनिसत्तमाः किं ब्रवीमि महाभागाः दुर्घटे अस्मिन् विमर्शने देवेषु विष्णुः कथितः सर्वगः सर्वपालकः यतः विराट् इदं सर्वम् उत्पन्नं सचराचरं ते सर्वे उपासन्ते नत्वा देवं परात्परं नारायणं हृषीकेशं वासुदेवं जनार्दनं तथा केचित् महादेवं शङ्करं शशिशेखरं त्रिनेत्रं पञ्चवक्त्रं च शूलपाणिं वृषध्वजं तथा वेदेषु सर्वेषु गीतं नाम्ना त्रयम्बकं कपर्दिनं पञ्चवक्त्रं गौरीदेह अर्धधारिणं कैलासवासी निवासनिरतं सर्वशक्तिसमन्वितं भूतवृन्दयुतं देवं दक्षयज्ञविघातकं तथा सूर्यं वेदविदः सायं प्रातः दिने दिने मध्याह्ने तु महाभागाः तुमन्ति विविधैः स्तवैः तथा वेदेषु सर्वेषु सूर्योपासनमुत्तमं परमात्मा इति विख्यातं नाम तस्य महात्मनः अग्निः सर्वत्र वेदेषु संस्तुतः वेदवित्तमैः इन्द्रश्चापि त्रिलोकेशः वरुणश्च तथा अपरः यथा गङ्गाप्रवाहैश्च बहुभिः परिवर्तते तथैव सर्ववेदेवेषु विष्णुः प्रोक्तः महर्षिभिः त्रीणि एव हि प्रमाणानि पठितानि सुपण्डितैः प्रत्यक्षं च अनुमानं च शाब्दं चैव तृतीयकं चत्वारि एव इतरे प्राहुः उपमानयुतानि च अर्थापत्तियुतानि अन्ये पञ्च प्राहुः महादयः सप्त पौराणिकाश्चैव प्रवदन्ति मनीषिणः एतैः प्रमाणैः दुर्ज्ञेयं यद्ब्रह्म परमं च तत् वितर्कश्च अत्र कर्तव्यः बुद्ध्या चैव आगमने च निश्चयात्मिकया युक्त्या विचार्य च पुनः पुनः प्रत्यक्षतः तु विज्ञानं चिन्त्यं मतिमता सदा दृष्टान्तेन अपि सततं शिष्टमार्ग अनुसारिणां विद्वांसो अपि वदन्ति एवं पुराणैः परिगीयते द्रुहिणे सृष्टिशक्तिश्च हरो पालनशक्तिता हरे संहारशक्तिश्च सूर्ये शक्तिः प्रकाशिका धरणशक्तिश्च शेषे कूर्मे तथैव च स आद्या शक्तिः परिणता सर्वस्मिन् या प्रतिष्ठिता दाहशक्तिः तथा वह्नौ समीरे प्रेरणात्मिका शिवोऽपि शवतां याति कुण्डलिन्या विवर्जितः शक्तिहीनस्तु यः कश्चित् असमर्थः स्मृतो बुधैः एवं सर्वत्र भूतेषु स्थावरेषु चरेषु च ब्रह्मादिस्तम्भपर्यन्तं ब्रह्माण्डे अस्मिन् महातपाः शक्तिहीनं तु निन्द्यं स्यात् वस्तुमात्रं चराचरम् अशक्तः शत्रुविजये गमने भोजने तथा एवं सर्वगता शक्तिः सा ब्रह्म इति विविच्यते सा उपास्या विविधैः सम्यक् विचार्या सुधिया सदा विष्णौ च सात्विकी शक्तिः तया हीनः अपि अकर्मकृत्
दुर्हिणे राजसी शक्तिः यया हीनः हि असृष्टिकृत् शिवे च तामसी शक्तिः तया संहारकारकः इति ऊह्यं मनसा सर्वं विचार्य च पुनः पुनः शक्तिः करोति ब्रह्माण्डं सा वै पालयते अखिलम् इच्छया संहर्ति एषा जगत् एतच्चराचरं न विष्णुः न हरः शक्रः न ब्रह्मा न च पावकः न सूर्यः वरुणः शक्तः स्वेसे कार्ये कथञ्चन तया युक्ता हि कुर्वन्ति स्वानि कार्याणि ते सुराः सा एव कारणकार्येषु प्रत्यक्षेण अवगम्यते सगुणा निर्गुणा सा तु द्विधा प्रोक्ता मनीषिभिः सगुणा रागिभिः सेव्या निर्गुणा तु विरागिभिः धर्मार्थकाममोक्षाणां स्वामिनी सा निराकुला ददाति वाञ्छितान् कामान् पूजिता विधिपूर्वकं न जानन्ति जना मूढाः तां सदा मायया वृताः जानन्तोऽपि नराः केचित् मोहयन्ति परानपि पंडिताः स्व उदरार्थं वै पाखण्डानि पृथक् पृथक् प्रवर्तयन्ति कलिना प्रेरिताः मन्दचेतसः कलौ अस्मिन् महाभागाः नानाभेदसमुत्थिताः न अन्ये युगे युगे तथा धर्मः वेदबाह्याः कथञ्चन विष्णुः चरति असौ उग्रं तपः वर्षाणि अनेकशः ब्रह्माहरः त्रयः देवाः ध्यायन्तः कमपि ध्रुवं कामयानाः सदा कामं ते त्रयः सर्वदा एव हि यजन्ति यज्ञान् विविधान् ब्रह्म विष्णु महेश्वराः ते वै शक्तिं परां देवीं ब्रह्माख्यां परमात्मिकां ध्यायन्ति मनसा नित्यां मत्वा सनातनीं तस्मात् शक्तिः सदा सेव्या विद्वद्भिः कृतनिश्चयैः निश्चयः सर्वशास्त्राणां ज्ञातव्यः मुनिसत्तमाः कृष्णात् श्रुतं मया च एतत् तेन ज्ञातं तु नारदात् पितुः सकाशात् तेनापि ब्रह्मणा विष्णुवाक्यतः न श्रोतव्यं न मन्तव्यम् अन्येषां वचनं बुधैः शक्तिः एव सदा सेव्या विद्वद्भिः कृतनिश्चयैः प्रत्यक्षम् अपि द्रष्टव्यम् अशक्तस्य विचेष्टितम् अतः सर्वेषु भूतेषु ज्ञातव्या शक्तिरेव हि इति श्रीमद्भागवते महापुराणे अष्टादशसहस्र्यां संहितायां प्रथमस्कन्धे आराध्य निर्णय वर्णनं नाम अष्टमोऽध्यायः श्रीजगदम्बार्पणमस्तु। अथ नवमोऽध्यायः सूत उवाच यथा विनिर्गता निद्रा देहात् तस्य जगद्गुरोः नेत्र आस्य नासिका बाहु हृदयेभ्यः तथा उरसः निःसृत्य गगने तस्थौ तामसी शक्तिः उत्तमा उदतिष्ठत् जगन्नाथः जृम्भमाणः पुनः पुनः तदा अपश्य स्थितं तत्र भयत्रस्तं प्रजापतिम् उवाच स महातेजा मेघगम्भीरया गिरा विष्णुः उवाच किम् आगतो असि भगवन् तपस्त्यक्त्वा अत्र पद्मज कस्मात् चिन्तातुरो असि त्वं भय आकुलितमानसः ब्रह्मा उवाच त्यक्तकर्णमलजौ देव दैत्यौ च मधुकैडभौ हन्तुं मां समुपायातौ घोररूपौ महाबलौ भयातयोः समायातः त्वत्समीपं जगत्पते त्राहि मां वासुदेव अद्य भयत्रस्तं विचेतनं विष्णुरुवाच तिष्ठ अद्य निर्भयः जातः तौ हनिष्यामि अहं किल युद्धाय आजग्मतुः मूढौ मत्समीपं गत आयुषौ सूत उवाच एवं वदति देवेशे दानवौ तौ महाबलौ विचिन्वानौ अजं च उभौ सम्प्राप्तौ मदगर्वितौ निराधारौ जले तत्र संस्थितौ विगतज्वरौ तौ ऊचतुः मे मदोन्मत्तौ ब्रह्माणं मुनिसत्तमाः पलायित्वा समायातः सन्निधौ अस्य किं ततः युद्धं कुरु हनिष्यावः पश्यतः अस्य एव सन्निधौ पश्चात् येनं हनिष्यावः सर्पभोगपरिस्थितं त्वम् अद्य कुरु सङ्ग्रामं दासो अस्मि इति च वावद सूत उवाच च श्रुत्वा वचनं विष्णुः तौ उवाच जनार्दनः कुरुत समरं कामं मया दानवपुङ्गवौ हरिष्यामि मदं च अहं युवयोः मत्तयोः किल आगच्छतं महाभागो श्रद्धा चेत् वा महाबलौ
सूत उवाच श्रुत्वा तद्वचनं च उभौ क्रोधव्याकुललोचनौ निराधारौ जलस्थौ च युद्ध उद्युक्तौ बभूवतुः मधुश्च कुपितः तत्र हरिणा सह संयुगं कर्तुं प्रचलितः तूर्णं कैटभस्थो तथा स्थितः बाहुयुद्धं तयोः आसीत् मल्लयोः इव मत्तयोः श्रान्ते मदौ कैटभस्थो संग्रामम् अकरोत् तदा मधुः कैटभश्च युयुधाते पुनः पुनः बाहुयुद्धेन रागान्धौ विष्णुना प्रभविष्णुना प्रेक्षकः तु तदा ब्रह्मा देवी चैव अन्तरिक्षगा न मम्लतुः तदा तौ तु विष्णुस्तु ग्लानिम् अवाप्तवान् पंचवर्षसहस्राणि यदा जातानि युध्यता हरिणा चिन्तितं तत्र कारणं मरणे तयोः पंचवर्षसहस्राणि मया युद्धं कृतं किल न शान्तौ दानवौ घोरौ शान्तो अहं च एतदद्भुतं क्व गतं मे बलं शौर्यं कस्मात् च इमौ अनामयौ किमत्र कारणं चिन्त्यं विचार्य मनसा तु इह इति चिन्तापरं दृष्ट्वा हरिं हर्षपरौ उभौ ऊचुतुः तौ मदोन्मत्तौ मेघगम्भीरनिस्वनौ तव नो चेत् बलं विष्णो यदि श्रान्तो असि युद्धतः ब्रूहि दासोऽस्मि वां नूनं कृत्वा शिरसि च अञ्जलिं न चेद् युद्धं कुरुष्व अद्य समर्थो असि महामते हत्वा तां निहनिष्यावः पुरुषं च चतुर्मुखं सूत उवाच श्रुत्वा तद्भाषितं विष्णुः तयोः तस्मिन् महा उददौ उवाच वचनं श्लक्ष्णं सामपूर्वं महामनाः हरिरुवाच श्रान्ते भीते त्यक्तशास्त्रे पतिते बालके तथा प्रहरन्ति न वीराः ते धर्म एष सनातनः पंचवर्षसहस्राणि कृतं युद्धं मया तु इह एको अहं भ्रातरौ वां च बलिनौ सदृशौ तथा कृतं विश्रमणं मध्ये युवाभ्यां च पुनः पुनः तथा विश्रमणं कृत्वा युद्धे अहं न अत्र संशयः तिष्ठतं हि युवां तावत् बलवन्तौ मदोत्कटौ विश्रम्य अहं करिष्यामि युद्धं वा न्यायमार्गतः सूत उवाच इति श्रुत्वा वचस्तस्य विश्रब्धौ दानवोत्तमौ संस्थितौ दूरतः तत्र संग्रामे कृतनिश्चयौ अतिदूरे च तौ दृष्ट्वा वासुदेवः चतुर्भुजः दद्यौ च मनसा तत्र कारणं मरणे तयोः चिन्ताज्ञानम् उत्पन्नं देवी दत्तवरौ उभौ कामं वाञ्छितमरणौ न मम्लतुः अतस्तु इमौ वृथा मया कृतं युद्धं श्रमो अयं मे वृथागतः करोमि च कथं युद्धम् एवं ज्ञात्वा विनिश्चयम् अकृते च तदा युद्धे कथं एतौ गमिष्यतः विनाशं दुःखदौ नित्यं दानवो वरदर्पितौ भगवत्या वरः दत्तः तया सोऽपि च दुर्घटः मरणं च इच्छया कामं दुःखितोऽपि न वाञ्छति रोगग्रस्तो अपि दीनो अपि न मुमुषति कश्चन कथं च इमौ मदोन्मत्तौ मर्तुकामो भविष्यतः ननु अद्य शरणं यामि विद्यां शक्तिं सुकामदां विना तया न सिद्ध्यन्ति कामाः सम्यक् प्रसन्नया एवं संचिन्तयमानस्तु गगने संस्थितां शिवाम् अपश्यत् भगवान् विष्णुः योगनिद्रां मनोहराम् कृत अंजलिः अमेयात्मा तां च तुष्टावयोगवित् विनाशार्थं तयोः तत्र वरदां भुवनेश्वरीं विष्णुरुवाच नमो देवी महामाये सृष्टिसंहारकारिणि अनादिनिधने चण्डी भुक्तिमुक्तिप्रदे शिवे न ते रूपं विजानामि सगुणं निर्गुणं तथा चरित्राणि कुतः देवी संख्यातीतानि यानि ते अनुभूतः मया ते अद्य प्रभावश्च अतिदुर्घटः यदहं निद्रया लीनः सञ्जातो अस्मि विचेतनः ब्रह्मणा च अतियत्नेन बोधितो अपि पुनः पुनः न प्रबुद्धः सर्वथा अहं संकोचित षडिन्द्रियः अचेतनत्वं सम्प्राप्तः प्रभावात् तव च अम्बिके त्वया मुक्तः प्रबुद्धो अहं युद्धं च बहुधा कृतं श्रान्तो अहं न च तौ श्रान्तौ त्वया दत्तवरौ ब्रह्माणं हन्तुमायातौ दानवो मदगर्वितौ आहूतौ च मया कामं
द्वन्द्वयुद्धायमानदे कृतं युद्धं महाघोरं मया ताभ्यां महार्णवे मरणे वरदानं ते ततो ज्ञातं महाद्भुतं ज्ञात्वा अहं शरणं प्राप्तः त्वाम् अद्य शरणप्रदां साहाय्यं कुरु मे मातः किन्नो अहं युद्धकर्मणा दृप्तौ तौ वरदानेन तव देव आर्तिनाशने हन्तुं माम् उद्यतौ पापौ किं करोमि क्व यामि च इत्युक्ता सा दता देवी स्मितपूर्वम् उवाचः प्रणमन्तं जगन्नाथं वासुदेवं सनातनं देवदेव हरे विष्णो कुरु युद्धं पुनः स्वयं वञ्चयित्वा तु इमौ शूरौ हन्तव्यौ च विमोहितौ मोहयिष्यामि अहं नूनं दानवो वक्रयादृशा जहि नारायण आशुत्वं मम माया विमोहितौ सूत उवाच तच्छ्रुत्वा वचनं विष्णुः तस्याः प्रीतिरस अन्वितं सङ्ग्रामस्थलम् आसाद्य तस्थौ तत्र महार्णवे तदा आयातौ च तौ वीरौ युद्धकामौ महाबलौ वीक्ष्य विष्णुं स्थितं तत्र हर्षयुक्तौ बभूवतुः तिष्ठ तिष्ठ महाकाम कुरु युद्धं चतुर्भुज दैवादीनौ विदित्वा अद्य नूनं जयपराजयौ स बलः जयमाप्नोति दैवात् जयति दुर्बलः सर्वथा एव न कर्तव्यौ हर्षशोकौ महात्मना पुरा वै बहवः दैत्याः जिता दानववैरिणा अधुना च आवयोः सार्धं युध्यमानः पराजितः सूत उवाच इत्युक्त्वा तौ महाबाहु युद्धाय समुपस्थितौ वीक्ष्य विष्णुः जगान आशु मुष्टिना अद्भुतकर्मणा तौ अपि अतिबलोन्मत्तौ जग्नुतुः मुष्टिना हरिम् एवं परस्परं जातं युद्धं परमदारुणं युध्यमानो महावीर्यौ दृष्ट्वा नारायणः तदा अपश्यत् सम्मुखं देव्याः कृत्वा दीनां दृशं हरिः सूत उवाच तं वीक्ष्य तादृशं विष्णुं करुणारससंयुतं जहास अतीव ताम्राक्षी वीक्षमाणा तदा असुरौ तौ जगान कटाक्षैः च कामबाणैः इव अपरैः मन्दस्मितयुतैः कामं प्रेमभावयुतैः अनु दृष्ट्वा मुमुहतुः पापौ देव्या वक्रविलोकनम् विशेषं यदि मन्वानौ कामबाणातिपीडितौ वीक्षमाणौ स्थितौ तत्र तां देवीं विशदप्रभां हरिणापि च तद्दृष्टं देव्याः तत्र चिकीर्षितं मोहितौ तौ परिज्ञाय भगवान् कार्यवित्तमः उवाच तौ हसंश्लक्ष्णं मेघगम्भीरया गिर वरयतां वीरौ युवयोः यो अभिवाञ्छितः ददामि परमप्रीतः युद्धेन युवयोः किल दानवा बहवः दृष्टाः युध्यमाना मया पुरा युवयोः सदृश कोऽपि न दृष्टः न च वै श्रुतः तस्मात् तुष्टो अस्मि कामं वै निस्तुलेन बलेन च भ्रात्रोः च वाञ्छितं कामं प्रयच्छामि महाबलौ सूत उवाच तच्छ्रुत्वा वचनं विष्णोः स अभिमानौ स्मरातुरौ वीक्षमाणो महामायां जगदानन्दकारिणीं तम् ऊचतुः च कामार्तौ विष्णुं कमललोचनौ हरे न याचकौ आवां त्वं किं दातुमिह इच्छसि ददौ तुभ्यं देवेश ददाव तुभ्यं देवेश दातारौ नौ च याचकौ प्रार्थय त्वं हृषीकेश मनो अभिलषितं वरं तुष्टौ स्वः तव युद्धेन वासुदेव अद्भुतेन च तस्योः तद्वचनं श्रुत्वा प्रत्युवाच जनार्दनः भवेतामद्य मे तुष्टौ मम वद्यौ उभौ अपि सूत उवाच तच्छ्रुत्वा वचनं विष्णोः दानवौ च अतिविस्मितौ वञ्चितौ इति मन्वानौ तस्तुः शोकसंयुतौ विचार्य मनसा तौ तु दानवौ विष्णुम् ऊचतुः प्रेक्ष्य सर्वं जलमयं भूमिं स्थलविवर्जितां हरे यो अयं वरः दत्तः त्वया पूर्वं जनार्दन सत्यवागसी देवेश देहि तं वाञ्छितं वरं निर्जले विपुले देशे हनस्व मधुसूदन वद्यौ आवां तु भवतः सत्यवाग् भव माधव स्मृत्वा चक्रं तदा विष्णुः तौ उवाच हसन् हरिः हन्मि अद्य वा महाभागो निर्जले विपुले स्थले इत्युक्त्वा देवदेवेश ऊरु कृत्वा अतिविस्तरौ दर्शयामास तौ तत्र निर्जलं च जलोपरि नास्ति अत्र दानवौवारि शिरसि मुञ्चताम् इह सत्यवाग् अहम् अद्यैव भविष्यामि च मां तथा तद आकर्ण्य वचः तथ्यं विचिन्त्य मनसा च तौ वर्धयामासतुः देहं योजनानां सहस्रकं भगवान् द्विगुणं चक्रे जगनं विस्मितौ तदा
शीर्षे सन्ददतां तत्र जगने परम अद्भुते रथ अंगेन तथा चिन्ने विष्णुना प्रभविष्णुना जगन उपरि वेगेन प्रकृष्टे शिरसि तयोः गतप्राणौ तदा जातौ दानवौ मधुकैडभौ सागरः सकलः व्याप्तः तदा वै मेधसा तयोः मेदिनी इति ततो जातं नाम पृथ्व्याः समन्ततः अवच्या मृत्तिका तेन कारणेन मुनीश्वराः इति वः कथितं सर्वं यत्पृष्टोऽस्मि सुनिश्चितं महाविद्या महामाया सेवनीया सदा बुधैः आराध्या परमाशक्तिः सर्वैः अपि सुरासुरैः न अतः परतरं किञ्चित् अधिकं भुवनत्रये सत्यं सत्यं पुनः सत्यं वेदशास्त्रार्थनिर्णयः पूजनीया पराशक्तिः निर्गुणा सगुणा अथवा इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां प्रथमस्कन्धे हरिकृतमधुकैडभवध वर्णनं नाम नवमोऽध्यायः। श्रीजगदम्बार्पणमस्तु। अथ दशमोऽध्यायः। ऋषय ऊचुः सूतपूर्वं त्वया प्रोक्तं व्यासेन अमिततेजसा कृत्वा पुराणमखिलं शुकाय अध्यापितं शुभं व्यासेन तु तपस्तप्त्वा कथम् उत्पादितः शुकः विस्तरं ब्रूहि सकलं यत्श्रुतं कृष्णतः त्वया। सूत उवाच प्रवक्ष्यामि शुक उत्पत्तिं व्यासात् सत्यवती सुतात् यथा उत्पन्नः शुकः साक्षात् योगिनां प्रवरो मुनिः मेरुशृङ्गे महारम्ये व्यासः सत्यवती सुतः तपश्चचारसोऽपि अति उग्रं पुत्रार्थं कृतनिश्चयः जपन् एकाक्षरं मन्त्रं वाग्बीजं नारदाश्रुतं ध्यायन् परां महामायां पुत्रकामः तपोनिधिः अग्नेः भूमेः तथा वायोः अन्तरिक्षस्य चापि अयं वीर्येण संमितः पुत्रः मम भूयात् इति स्मः। अतिष्ठत् स गत आहारः शतसंवत्सरं प्रभुः आराधयन् महादेवं तथैव च सदाशिवां शक्तिः सर्वत्र पूज्येति विचार्य च पुनः पुनः अशक्तः निन्द्यते लोके शक्तस्तु परिपूज्यते। यत्र पर्वतशृङ्गे वै कर्णिकार वन अद्भुते क्रीडन्ति देवताः सर्वे मुनयश्च तपो अधिकाः आदित्या वसवो रुद्राः मरुतश्च अश्विनौ तथा वसन्ति मुनयः यत्र ये च अन्ये ब्रह्मवित्तमाः तत्र हेमगिरेः शृङ्गे सङ्गीतध्वनिनिनादिते। तपश्चचार धर्मात्मा व्यासः सत्यवती सुतः ततो अस्य तेजसा व्याप्तं विश्वं सर्वं चराचरम् अग्निवर्णा जटा जाता पाराशर्यस्य धीमतः ततो अस्य तेज आलक्ष्य भयम् आप शचीपतिः दुरासाहं तदा दृष्ट्वा भयत्रस्तं श्रमातुरम् उवाच भगवान् रुद्रः मघवन्तं तथा स्थितं शङ्कर उवाच कथम् इन्द्र अद्य भीतोऽसि किं दुःखं ते सुरेश्वर अमर्षः नैव कर्तव्यः तापसेषु कदाचन तपश्चरन्ति मुनयः ज्ञात्वा मां शक्तिसंयुतं न तु एते अहितम् इच्छन्ति तापसाः सर्वथा एव हि इत्युक्तवचनः शक्रः तम् उवाच वृषध्वजं कस्मात् तपस्यति व्यासः को अर्थः तस्य मनोगतः। शिव उवाच पार्याशर्यस्तु पुत्रार्थी तपश्चरति दुश्चरं पूर्णवर्षशतं जातं ददामि अद्य सुतं शुभं। सूत उवाच इत्युक्त्वा वासवं रुद्रः दयया मुदित आननः गत्वा ऋषिसमीपं तु तम् उवाच जगद्गुरुः उत्तिष्ठ वासवी पुत्रः ते भविता शुभः सर्वतेजोमयः ज्ञानी कीर्तिकर्ता तव अनग अखिलस्य जनस्य अत्र वल्लभः ते सुतः सदा भविष्यति गुणैः पूर्णः सात्विकैः सत्यविक्रमः। सूत उवाच तद् आकर्ण्य वचः श्लक्ष्णं कृष्णद्वैपायनः तदा शूलपाणिं नमस्कृत्य जगाम आश्रमम् आत्मनः स गत्वा आश्रमम् एव आशु बहुवर्ष श्रमातुरः अरणीसहितं गुह्यं ममन्त अग्निं चिकीर्षया मन्थनं कुर्वतः तस्य चित्ते चिन्ताभरः तदा प्रादुर्बभूव सहसा सुता उत्पत्तौ महात्मनः मन्थान अरणिसंयोगात् मन्थनाच्च समुद्भवः
पावकस्य यदा तद्वत् कथं मे स्यात् सुतोद्भवः पुत्रारणिः तु या ख्याता सा मम अद्य न विद्यते। तरुणी रूपसम्पन्ना कुलोत्पन्ना पतिव्रता कथं करोमि कान्तां च पादयोः शृङ्खलासमां पुत्र उत्पादनदक्षां च पातिव्रत्ये सदा स्थितां पतिव्रता अपि दक्षापि रूपवती अपि कामिनी सदा बन्धनरूपा च स्वेच्छा सुखविदायिनी शिवो अपि वर्तते नित्यं कामिनी पाशसंयुतः कथं करोमि अहं च अत्र दुर्घटं च गृहाश्रमम् एवं चिन्तयतः तस्य घृताची दिव्यरूपिणी प्राप्ता दृष्टिपथं तत्र समीपे गगने स्थिता तां दृष्ट्वा चञ्चल अपाङ्गीं समीपस्थां वर अप्सरां पञ्चबाणपरीत अङ्गः तूर्णमासीत् धृतव्रतः चिन्तयामास च सदा तदा किं करोमि अद्य सङ्कटे धर्मस्य पुरतः प्राप्ते कामभावे दुरासदे अङ्गीकरोमि यदि येनां वञ्चनार्थम् इह आगतां हसिष्यन्ति महामानः तापसाः मां तु विह्वलं तपस्तप्त्वा महाघोरं पूर्णवर्षशतं तु इह दृष्ट्वा अप्सरां च विवशः कथं जातः महातपाः कामं निन्दापि भवतु यदि स्यात् अतुलं सुखं गृहस्थाश्रमसम्भूतं सुखदं पुत्रकामदं स्वर्गदं च तथा प्रोक्तं ज्ञानिनां मोक्षदं तथा न भविष्यन्ति तन्नूनम् अनया देवकन्यया नारदात् च मया पूर्वं श्रुतम् अस्ति कथानकं यथा ऊर्वशीवशः राजा पराभूतः पुरूरवाः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां प्रथमस्कन्धे शिववरदानवर्णनं नाम दशमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।